यत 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 आचरति आचरति श्रेष्ठः श्रेष्ठः तत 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 एव एव इतरः इतरः जनः जनः सः सः यत यत प्रमाणम् प्रमाणम् कुरुते कुरुते लोकः लोकः तत तत् अनुवर्तते अनुवर्तते यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः तत् तत् एवेतरो जनः तत्तद् एवेतरो जनः स यत् प्रमाणं कुरुते स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते लोकस्तद् अनुवर्तते यद्यदाचरति श्रेष्ठः तत्तद् ेतरो जनः यद्यदाचरति श्रेष्ठः तत्तद् एवेतरो जनः स यत् कुरुते लोकस्तद् अनुवर्तते स यत् कुरुते लोकस्तद् अनुवर्तते यद्यदाचरति श्रेष्ठः तत्तदेवे जनः स यत् कुरुते लोकस्तद् अनुवर्तते यद्यदाचरति श्रेष्ठः तत्तदेवे जनः स यत्प्रमाणं कुरुते

ಯಾವ ಉನ್ನತವಾದ ಮಾನದಂಡಗಳನ್ನು ತೋರಿಸುತ್ತಾರೋ ಎಲ್ಲ ಪ್ರಪಂಚವು ಅದನ್ನು ಅನುಸರಿಸುತ್ತದೆ ನ ನ ಮೇ ಮೇ ಅಸ್ತಿ ಅಸ್ತಿ ಕರ್ತವ್ಯಂ

स्ति कर्तव्यम् न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चनवाप्तमवाप्तव्यम्वाप्तमवाप्तव्यम् वर्त एव च कर्मणि च कर्मणि न मे पार्थास्ति कर्तव्यम् त्रिषु किञ्चन न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चनवाप्तमवाप्तव्यम् एव च कर्मणिव्यम् वर्त एव च कर्मणि न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिशुलोकेषु किंचन नानवाप्तमवाप्तव्यम् वर्तयेव च कर्मणि There is no duty for me to do in all the three worlds, O Partha. Nor do I have anything to gain or attain. Yet ಐಎಂ ಎಂಗೇಜ್ಡ್ ಇನ್ ಡ್ಯೂಟೀಸ್ ಓ ಪಾರ್ಥನೆ ನಾನು ಮೂರು ಲೋಕಗಳಲ್ಲಿಯೂ ಮಾಡಬೇಕಾದ ಕರ್ತವ್ಯವಿಲ್ಲ ಅಥವಾ ನಾನು ಗಳಿಸಲು ಅಥವಾ ಸಾಧಿಸಲು ಏನೂ ಇಲ್ಲ ಆದರೂ ನಾನು ನಿಗದಿತ ಕರ್ತವ್ಯಗಳಲ್ಲಿ ತೊಡಗಿಸಿಕೊಂಡಿದ್ದೇನೆ यदि यदि ही ही अहम अहम न न वर्तेयम वर्तेयम जातु जातु कर्मणि कर्मणि अतंद्रितः अतंद्रितः मम मम वर्तम वर्तम अनुवर्तन्ते अनुवर्तन्ते, अनुवर्तन्ते मनुष्याः मनुष्याः पार्थ पार्थ सर्वशः सर्वशः यदीह्यहम् न वर्तेयम् यदि अहम् न वर्तेयम् जातुकर्मण्यतन्द्रितः जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः यदि ह्यहम् न वर्तेयम् जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेयम् जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि अहम् न वर्तेयम् जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहम् न वर्तेयम् जातुकर्मण्यतन्द्रितः ಮಮ ವರ್ತಮಾನುವರ್ತಂತೆ ಮನುಷ್ಯಃ ಪಾರ್ಥ ಸರ್ವಶಃ ಫಾರ್ ಇಫ್ ಐ ಡಿಡ್ ನಾಟ್ ಕೇರ್‌ಫುಲ್ಲಿ ಪರ್ಫಾರ್ಮ್ ದ ಪ್ರಿಸ್ಕ್ರೈಬ್ಡ್ ಡ್ಯೂಟೀಸ್ ಓ ಪಾರ್ಥ ಆಲ್ men ವುಡ್ ಫಾಲೋ ಮೈ ಪಾಥ ಇನ್ ಆಲ್ ರೆಸ್ಪೆಕ್ಟ್ಸ್ ಏಕೆಂದರೆ ನಾನು ಸೂಚಿಸಿದ ಕರ್ತವ್ಯಗಳನ್ನು ಎಚ್ಚರಿಕೆಯಿಂದ ನಿರ್ವಹಿಸದಿದ್ದರೆ ಓ ಪಾರ್ಥ ಎಲ್ಲ ಮನುಷ್ಯರು ಎಲ್ಲ ವಿಷಯಗಳಲ್ಲಿ ನನ್ನ ಮಾರ್ಗವನ್ನು ಅನುಸರಿಸುತ್ತಾರೆ